पितरं मातरं धारान् पुत्रान् बन्धून् सखीन् गुरून् रत्नानि धनधान्यानि क्षेत्राणि च गृहाणि च सर्वधर्मान् च सर्वकामान् च साक्षरान् लोकविक्रान्तचरणौ शरणं ते व्रजं विभो त्वमेव माता च पिता त्वमेव त्वमेव बन्धोश्च कुरुस्त्वमेव त्वमेव विद्याद्रविणं त्वमेव त्वामेव त्वमेव सर्वं मम देवदेवां पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च कुरुर्गरीयान् न त्वत्समोऽस्थ्यभ्यधिककुतोऽन्यो लोकत्रयेभ्य प्रतिमप्रभावा तस्मात् प्रणम्य प्रणिधाय कायं प्रसाधये त्वा पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियया अर्हासिदेव